भारतीय अंतरिक्ष अनुसंधान संगठनस्य संचारोपग्रहस्य जी सेट 30 इत्यस्य एरियन 5 प्रक्षेपण यानेन साफल्येन जियोसीन क्रोनस ऑर्बिट मध्ये प्रक्षेपणं कृतम्। मिजोरमतः विस्थापितानां 30,000 ब्रू आदिवासी जनानां कृते त्रिपुरायां गृहावासः प्रदास्यते। अमित शाहस्य त्रिपुरा मिजोरम मुख्यमंत्रीणां ब्रू समुदाय प्रतिनिधि सदस्यानां उपस्थितौ त्रिपक्षीया संधिः संजाता। जम्मू कश्मीर आरक्षी बलेन जैश ए मोहम्मदस्य 5 आतंकवादिनः निगडिताः। आतंकवादिभ्यः बहुल मात्रायां विस्फोटक सामग्री संप्राप्ता। प्रधानमन्त्रिणा भणितं यत् घृणा हिंसा संघर्ष आतंकवाद इत्यादिभ्यः मुक्त्यर्थं भारतीया जीवनशैली विश्वस्य कृते आदर्शोत्तमा वर्तते। ग्लोबलाइजिंग इंडियन थॉट विषयोपरि सम्मेलनस्य उद्घाटनावसरे प्रधानमन्त्रिणा प्रकटिताः स्वविचाराः। ऑस्ट्रेलिया भारतयोः मध्ये त्रि एकदिवसीय क्रिकेट श्रृंखलायाः द्वितीया स्पर्धा अद्य राजकोटे क्रीडिष्यते। प्रथमायां स्पर्धायां पराजयं प्राप्य भारतं श्रृंखला समानार्थं प्रयासरतो भविष्यति। अभिवादये, अहम् अस्मि सुरेश चंदः शर्मा, अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन्। अथ वार्ताः विस्तरेण। भारतीय अंतरिक्ष अनुसंधान संघटनस्य संचारोपग्रहस्य जी सेट 30 इत्यस्य एरियन 5 प्रक्षेपण यानेन साफल्येन जियोसीन क्रोनस ऑर्बिट मध्ये प्रक्षेपणं कृतम्। जी सेट 30 उपग्रह भारतीय समयानुसारेण प्रातः 5:30 निमेषोत्तर द्विवादने दक्षिण अमेरिकायाः उत्तर पूर्वी तटे कोरौ इत्यस्य एरियर प्रक्षेपण परिसरात् प्रक्षेपितः। भारतीय अनुसंधान संगठन अनुसारेण 30 वर्ष नियोगात्मक जी सेट 30 उपग्रह डीटीएच वी सेट सौविध्यानां कृते क्रियाशीलः संचारोपग्रहो वर्तते। एतस्य उपयोगः व्यापक रूपेण संचार जगति नैकानां क्षेत्राणां कृते भविष्यति। यः केंद्र प्रशासनेन त्रिपुरा मिजोरम राज्ययोः ब्रू समुदायस्य च मध्ये एकस्याम संधौ हस्ताक्षरं कृतम्। प्रावधानेन अनेन गत 22 वर्षेभ्यः विद्यमानानां ब्रू शरणार्थिनां समस्यानां निराकरणं भविष्यति। अस्मिन् अभ्युपगमे गृहमंत्री अमित शाह, त्रिपुरायाः मुख्यमंत्री विप्लव कुमार देवः, मिजोरमस्य मुख्यमंत्री जोरमथंगा प्रभृतृणां नेतृणां उपस्थितौ नवदिल्ल्यां हस्ताक्षरम् अभवत्। अस्यां संधौ 30,000 शरणार्थिनः त्रिपुरायां स्थापयिष्यते। केन्द्रीय प्रशासनेन ब्रू समुदायस्य जनानां पुनर्वासाय 6,000 कोटि रूप्यकाणां साहाय्य राशिः प्रदास्यते। द्विवर्ष पर्यन्तं भक्ष्यापनः प्रशासनेन प्रदास्यते। पुनश्च गृह निर्माणाय 1,50,000 रूप्यकाणां साहाय्य राशिः अपि प्रदास्यते। प्रधानमन्त्रिणा नरेन्द्र मोदिना ब्रू रियांग शरणार्थिनः त्रिपुरायां स्थायी रूपेण पुनर्विस्थापयितुं कृतस्य संदेहे स्वागतं कृतम्। तेन भणितं यत् प्रावधानेन अनेन ब्रू रियांग शरणार्थिनां कृते साहाय्यं भविष्यति। तेन एतदपि कथितं यत् ब्रू रियांग शरणार्थिनः प्रशासनस्य नैकानां योजनानां साहाय्यं प्राप्तुं शक्यन्ते। गणतंत्र दिवसात् पूर्वं गुरुवासरे श्रीनगरे आतंकी संघटनस्य जैश ए मोहम्मद इत्यस्य एकस्य समूहस्य 5 आतंकवादिनः निग्रहणं आरक्षीदलैः कृतम्। आरक्षीदलेन संसूचितं यत् एतेभ्यः 5 आतंकवादिभ्यः विस्फोटक सामग्री प्राप्ता। तेन इदमपि संसूचितं यत् गृहीतः आतंकवादिषु हजरत बलस्य एजाज अहमद शेखः, असार कोलनी हजरत बलस्य उमर हमीद शेखः, इम्तियाज अहमद चिकलाच, इलाही बाग सौरायः, साहिल फारूक गोजरी प्रभृतयः आतंकवादिनः सम्मिलिताः सन्ति।
प्रधानमन्त्रिणा नरेन्द्रमोदिना गतदिवसे भारतीय प्रबन्धन संस्थान कोझिकोडे ग्लोबलाइजिंग इंडियन थॉट इति विषयोपरि आयोजितस्य सम्मेलनस्य दृश्य श्रव्य संचार माध्यमेन उद्घाटनं कृतम्। अस्मिन् अवसरे तेन भणितं यत् घृणा हिंसा संघर्ष आतंकवाद इत्यादिभ्यः मुक्त्यर्थं विश्वस्य कृते भारतीया जीवनशैली आदर्शोत्तमा वर्तते। प्रधानमन्त्रिणा निगदितं यत् भारतं प्रगतेः विकासस्य च पथि तीव्ररूपेण अग्रेसारितं वर्तते एवं च भारतेन वित्तीय समावेशनस्य उल्लेखनीया उपलब्धिः सम्प्राप्ता वर्तते। प्रधानमन्त्रिणा भणितं यत् यत्र वैचारिकी स्वतंत्रता यू कैन सी इट इन द मैनर इन विच इंडिया हैज अचीव रिमार्केबल फाइनेंशियल इंक्लूजन और हाउ वी हैव रोल आउट द वर्ल्ड लार्जेस्ट हेल्थ केयर प्रोग्राम in the world or how India has given crores of smoke-free kitchen to millions. Millions of homes have been made for the poorest of the poor. Look at our election process. Millions of voters vote peacefully. Polling booths are set up where there is even one voter in remote areas. No wonder India's position in the world order is rising. प्रधानमन्त्रिणा भणितं यत् यत्र वैचारिकी स्वतंत्रता भवति तत्र विभिन्नानां विचाराणां नवाचाराणां च कृते सम्माननं स्वाभाविकरूपेण सम्प्राप्यते। मोदिना नवाचाराणां क्षेत्रे उत्कृष्टप्रदर्शनार्थं भारतीय प्रबन्धन संस्थानस्य प्रशंसा अपि कृता। राष्ट्रपतेः डोनाल्ड ट्रंपस्य ऐतिहासिक महाभियोगस्य कृते अमेरिकी संसदः सदस्यान् जूरी सदस्यरूपेण कार्यकर्तृत्वेन शपथः प्रददात्। अस्य महाभियोगस्य अध्यक्षेण अमेरिकी उच्चतम न्यायालयस्य प्रधान न्यायाधीशेन जूरी सदस्यान् शपथः प्रदत्तः। जनतांत्रिक दलस्य सांसदेन एडम शिफेन दिसंबर मासे प्रतिनिधिसभया ट्रंप विरुद्धं सत्ता दुरुपयोगस्य कांग्रेसस्य कार्ये अवरोध प्रदानस्य आरोपाः प्रकटिताः आसन्। महाभियोग नियमानुसारेण राष्ट्रपतेः दोषसिद्धार्थं संसदि द्वित्रयात्मक बहुमतस्य आवश्यकता भवति एवं च डोनाल्ड ट्रंपेन एते आरोपाः निरस्तीकृताः। भारत ऑस्ट्रेलियायोः मध्ये त्रि एकदिवसीय क्रिकेट श्रृंखलायाः द्वितीया स्पर्धा अद्य राजकोटे क्रीडिष्यते। प्रथमायां स्पर्धायां पराजयं प्राप्य भारतं श्रृंखला समानार्थं प्रयासरतो भविष्यति एवमेव ऑस्ट्रेलिया श्रृंखला विजयार्थं रणक्षेत्रे अग्रेसारितो भविष्यति। यदि ऑस्ट्रेलिया स्पर्धायां अस्यां विजयो भवति तर्हि तस्य भारतीय गृह प्रांगणे निरन्तरं द्वितीयः एकदिवसीय श्रृंखला विजयो भविष्यति। दक्षिण अफ्रीकायाः केपटाउन नगरे अद्य आईसीसी अंडर 19 विश्वकप स्पर्धायाः प्रारंभो भविष्यति। भारतीय क्रीडकाः पंचवारं स्पर्धामिमां जेतुम् उद्यताः सन्ति। भारतीय दलम् 2000+ वर्षात् अस्यां स्पर्धामालिकायां स्वप्रभुत्वं भजते। स्पर्धामालिकायां भागगृहीतेषु अन्यदलेषु पाकिस्तान ऑस्ट्रेलिया इंग्लैंड न्यूजीलैंड इत्यादीनां देशानां दलानि सम्मिलितानि सन्ति। अद्य प्रथमस्पर्धा दक्षिण अफ्रीका अफगानिस्तानयोः मध्ये क्रीडिष्यते। वार्तासंस्करणम् एतत् सम्पद्यते। अधुना अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात्तावत् शुभं मङ्गलम्।